अन्नदाता सुखी भव अन्नदाता सुखी भव देवराज्यसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्ति तं दिगम्बरम् काशिकापुरादिनाथकालभैरवं भजे भानुकोटिबास्परं भवाद्वितारकम्परं नीलकण्ठमीचितार्ददायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालवैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित् त्रिताण्डव काशिकापुरादिनाथ कालभैरवंभजे मुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहेम किङ्किनीलसड्घटिं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशक शोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवंभजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्टमोक्षनं काशिकापुरादिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसि ായക്കം കലി കാം കാശി കാപുരാദി കാൈരവം ഭജ ഭൂതസംഗനായ വിശാല കീർത്തിയായകം കാശീവാസി പാപശോധകം വിഭും നീതിമാർഗോവി